ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहृदिवन्दोष्टूयमानोऽप्यगुणो विभर्वजयतेतरां पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते णिच् प्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 15 पाठः गतपाठः प्रवृत्तः। अस्मिन् 15 पाठे तत्र अस्माभिः सर्वादौ तावत् गूहयति नाम ऊदुपधाय अगोहः इति यत् पूर्वं सूत्रं पठितं तत् सूत्रं ग्रन्थकारेण यद् स्मारितं तस्य रूपाणि उक्तानि। ततः दोषोऽणौ इति सूत्रं पठितं। तत्र दुष्यतेः उपधायाः ऊत् स्यात्, दूषयति इति रूपं साधितं। ततः वाचित्तविरागे इति तत्र अस्माभिः सूत्रं पठितं। तत्रोक्तं विरागः अप्रीतता इति। ततः च चित्तं दूषयति दोषयति वा कामः इति उदाहरणं विकल्पेन उदाहरणद्वयं सिद्धं। यतोहि अत्र ऊदादेशः विकल्पेन। तदनन्तरं भ्वादौ चुरादौ च मितः ये उक्ताः तेषां वृद्धेः अनन्तरम् अत्र मितां ह्रस्वः इत्यनेन ह्रस्वः भवति इति पठिता व्यवस्था स्मारिता। घटयति इति रूपं साधितं। ततः तत्र जनीजिरीषक्सनुरञ्जोमन्ताश्च इति गणसूत्रं यत् पठितं तदपि स्मारितं। जनयति जरयति इति उदाहरणद्वयं साधितं। जृणातेस्तु जारयति नाम क्रयादिगणस्थः जृधातुः अत्र नास्ति, अतः तत्र तु जारयति इत्येव भवति। ततः वार्तिकं पठितं रञ्जधातोः विषये। रञ्जेरणौ मृगरमणनलोपो वक्तव्यः इति। मृगरमणम् आखेटकम् इति तत्र उक्तम्, अतः नलोपे सति रजयति मृगान् इति रूपं तत्र दृष्टं। ततः मृगः इति किं, रञ्जयति पक्षिणः इति पठितं। रमणादन्यत्र तु रञ्जयति मृगान् तृणदानेन इति तत्र उक्तं। नाम अत्र मृगरमणार्थः नास्ति, अतः न लोपोऽपि न भवति इति पठितं। ततः परं तत्र चुरादिषु ज्ञपादिः चिञ् इति पठितः। तत्र चिस्फुरोरणौ इति आत्वपक्षे एवं खलु इति आत्वे पुकि मित्वाभावात् ह्रस्वाभावे चापयति इति रूपं भवति इत्युक्तम्। चपयति चययति इति तु सर्वं पूर्वं पठितं, तत् स्मारितम् एवं किल। नैव आत्वाभावपक्षेपि चययति इत्येव, यतोहि तत्र आयादेशः भवति इति कृत्वा इदं तत्र लभ्यते। परन्तु तत्र स्वादिगणस्थः यः चिञ् धातुः तत्र तु उक्तं चिनोतेस्तु चापयति एवं खलु। तत्र श्नुविकरणस्य तु चिञ् धातोः हेतुमण्णौ चिस्फुरोर्णौ इति आत्वेपुकि मित्वाभावात् ह्रस्वाभावे चापयति इति रूपम्। आत्वाभावपक्षे वृद्धौ आयादेशे मित्वाभावात् ह्रस्वाभावे चाययति इति रूपं भवति इति तत्र उक्तम्। इमानि एव रूपाणि अस्माभिः अत्र साध्यमानानि सन्ति। नाम प्रकृते तत्र चापयति इत्यादीनि रूपाणि अत्र वक्तव्यानि सन्ति। अत्र विचारस्य आरम्भमात्रमेव अस्माभिः कृतमासीत् गते पाठे। समीचीनम्। आम्, तत्र लटः लिटः रूपाणि अपि उक्तानि आसन् चापि इत्येतस्य। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। चुरादिष्विति चुरादिषु ज्ञपादिपञ्चकान्तर्गतश्च
चियधातुरस्ति तस्मात् स्वार्थणिचि कृते चिस्फुरोर्णौ इति आत्वपक्षे पुकि मित्वादुपदः ह्रस्वे चपयतीति रूपम् आत्वाभावे तु वृद्धौ आयादेशे मित्वात् ह्रस्वे चयेयति रूपम् उक्तं चुरादौ इत्यर्थः। चिनोते स्त्वितीष्णुविकरणस्य तु चियधातोः हेतुमण्णौ चिस्फुरोर्णौ इति आत्वे पुकि मित्वाभावात् ह्रस्वाभावे चापयतीति रूपम् आत्वाभावे वृद्धौ आयादेशे मित्वाद्ध्रस्वाभावाभावे चाययतीति रूपमित्यर्थः। एतावत्पर्यन्तः व्याख्याभागः अस्माभिः पठितः। एतावांश्च विशेषः गते पाठे प्रवृत्तः। अयं पञ्चदशः पाठः अस्माकं क्रमे णिच् प्रकरणस्य प्रवृत्तः अभूत्। अधुना तावत् तिङन्ते णिच् प्रकरणस्यास्य अस्मत्क्रमे षोडशः पाठः तत्र आरब्धो भवति। चापि इत्येतस्य लुटि परस्मैपदपक्षे आदौ रूपाणि वक्तव्यानि सन्ति। चापयिता चापयितारौ चापयितारः चापयितासि चापयितास्थः चापयितास्था चापयितास्मि चापयितास्वः चापयितास्मः आत्मनेपदपक्षे। चापयिता चापयितारौ चापयितारः चापयितासे चापयितासाथे चापयिताध्वे चापयिताहे चापयितास्वहे चापयितास्महे। ततः लृटि परस्मैपदपक्षे चापयिष्यति चापयिष्यतः चापयिष्यन्ति चापयिष्यसि चापयिष्यथः चापयिष्यथ चापयिष्यामि चापयिष्यावः चापयिष्यामः आत्मनेपदपक्षे। चापयिष्यते चापयिष्येते चापयिष्यन्ते चापयिष्यसे चापयिष्येथे चापयिष्यध्वे चापयिष्ये चापयिष्यावहे चापयिष्यामहे। ततः लोटि परस्मैपदपक्षे चापयतु चापयतात् चापयतां चापयन्तु चापय चापयतात् चापयतं चापयत चापयानि चापयाव चापयाम आत्मनेपदपक्षे। चापयतां चापयेतां चापयन्तां चापयस्व चापयेथां चापयध्वं चापयै चापयावहै चापयामहि। ततः लङि परस्मैपदपक्षे अचापयत् अचापयताम् अचापयन् अचापयः अचापयतम् अचापयत अचापयम् अचापयाव अचापयाम आत्मनेपदपक्षे। अचापयता अचापयेताम् अचापयन्त अचापयथाः अचापयेथाम् अचापयध्वम् अचापये अचापयावहि अचापयामहि। ततः विधिलिङि परस्मैपदपक्षे चापयेत् चापयेतां चापयेयुः चापयेः चापयेतं चापयेत चापयेयं चापयेव चापयेम आत्मनेपदपक्षे। चापयेत चापयेयातां चापयेरन् चापयेथाः चापयेयाथां चापयेध्वं चापयेय चापयेवहि चापयेमहि। ततः आशीलिङि परस्मैपदपक्षे चाप्यात् चाप्यास्तां चाप्यासुः चाप्याः चाप्यास्तं चाप्यास्त चाप्यासं चाप्यास्व चाप्यास्म आत्मनेपदपक्षे। चापयीषीष्ट चापयीषीयास्तां चापयीषीरन् चापयीषीष्ठाः चापयीषीयास्थां चापयीषीढ्वं चापयीषीय चापयीषीवहि चापयीषीमहि। ततः लुङि परस्मैपदपक्षे अचीचपत् अचीचपताम् अचीचपन् अचीचपः अचीचपतम् अचीचपत अचीचपम् अचीचपाव अचीचपाम आत्मनेपदपक्षे। अचीचपता अचीचपेताम् अचीचपन्त अचीचपथाः अचीचपेथाम् अचीचपध्वम् अचीचपे अचीचपावहि अचीचपामहि। ततः लृङि परस्मैपदपक्षे अचापयिष्यत् अचापयिष्यताम् अचापयिष्यन् अचापयिष्यः अचापयिष्यतम् अचापयिष्यत अचापयिष्यम् अचापयिष्याव अचापयिष्याम आत्मनेपदपक्षे। अचापयिष्यत अचापयिष्येताम् अचापयिष्यन्त अचापयिष्यथाः अचापयिष्येथाम् अचापयिष्यध्वम् अचापयिष्ये अचापयिष्यावहि अचापयिष्यामहि। ततः एवम् इदानीं तदेव आत्वाभावपक्षे वृद्धौ आयादेशे च णौ लटि परस्मैपदपक्षे नाम चायि इति धातोः लटि परस्मैपदपक्षे चाययति चाययतः चाययन्ति चाययसि चाययथः चाययथ चाययामि चाययावः चाययामः आत्मनेपदपक्षे। चाययते चाययेते चाययन्ते चाययसे चाययेथे चाययध्वे चायये चाययावहे चाययामहे। ततः लिटि परस्मैपदपक्षे चाययाञ्चकार चाययाञ्चक्रतुः चाययाञ्चक्रुः चाययाञ्चकर्थ चाययाञ्चक्रतुः चाययाञ्चक्र चाययाञ्चकार चाययाञ्चकर चाययाञ्चकृव चाययाञ्चकृम भुविलिटि चाययां बभूव चाययां बभूवतुः चाययां बभूवुः चाययां बभूविथ चाययां बभूवथुः चाययां बभूव चाययां बभूव चाययां बभूविव चाययां बभूविम असिलिटि चाययामास चाययामासतुः चाययामासुः चाययामासिथ चाययामासथुः चाययामास चाययामास चाययामासिव चाययामासिम। ततः आत्मनेपदपक्षे चाययाञ्चक्रे चाययाञ्चक्राते चाययाञ्चक्रिरे
चाययाञ्च कृषे चाययाञ्च क्राथे चाययाञ्च क्रीड्वे चाययाञ्च चक्रे चाययाञ्च क्रिवहे चाययाञ्च क्रिमहे। लुटि परस्मैपदपक्षे चाययिता चाययितारौ चाययितारः चाययितासि चाययितास्थः चाययितास्था चाययितास्मि चाययितास्वः चाययितास्मः। आत्मनेपदपक्षे चाययिता चाययितारौ चाययितारः चाययितासे चाययितासाथे चाययिताध्वे चाययिताहे चाययितास्वहे चाययितास्महे। ततः लृटि परस्मैपदपक्षे चाययिष्यति चाययिष्यतः चाययिष्यन्ति चाययिष्यसि चाययिष्यथः चाययिष्यथ चाययिष्यामि चाययिष्यावः चाययिष्यामः। आत्मनेपदपक्षे चाययिष्यते चाययिष्येते चाययिष्यन्ते चाययिष्यसे चाययिष्येथे चाययिष्यध्वे चाययिष्ये चाययिष्यावहे चाययिष्यामहे। ततः लोटि परस्मैपदपक्षे चाययतु चाययतात् चाययतां चाययन्तु चायय चाययतात् चाययतं चाययत चाययानि चाययाव चाययाम। आत्मनेपदपक्षे चाययतां चाययेतां चाययन्तां चाययस्व चाययेथां चाययध्वं चाययै चाययावहै चाययामहै। ततः लङि परस्मैपदपक्षे अचाययत् अचाययताम् अचाययन् अचाययः अचाययतम् अचाययत अचाययम् अचाययाव अचाययाम। आत्मनेपदपक्षे अचाययत अचाययेताम् अचाययन्त अचाययथाः अचाययेथाम् अचाययध्वम् अचायये अचाययावहि अचाययामहि। ततः विधिलिङि परस्मैपदपक्षे चाययेत् चाययेतां चाययेयुः चाययेः चाययेतं चाययेत चाययेयं चाययेव चाययेम। आत्मनेपदपक्षे चाययेत चाययेयातां चाययेरन् चाययेथाः चाययेयाथां चाययेध्वं चाययेय चाययेवहि चाययेमहि। ततः आशीलिङि परस्मैपदपक्षे चाय्यात् चाय्यास्तां चाय्यासुः चाय्याः चाय्यास्तं चाय्यास्त चाय्यासं चाय्यास्व चाय्यास्म। आत्मनेपदपक्षे चाययीषीष्ट चाययीषीयास्तां चाययीषीरन् चाययीषीष्ठाः चाययीषीयास्थां चाययीषीढ्वं चाययीषीय चाययीषीवहि चाययीषीमहि। लुङि परस्मैपदपक्षे अचीचयत् अचीचयताम् अचीचयन् अचीचयः अचीचयतम् अचीचयन् अचीचयत अचीचयम् अचीचयाव अचीचयाम। आत्मनेपदपक्षे अचीचयत अचीचयेताम् अचीचयन्त अचीचयथाः अचीचयेथाम् अचीचयध्वम् अचीचये अचीचयावहि अचीचयामहि। लृटि परस्मैपदपक्षे अचाययिष्यत् अचाययिष्यताम् अचाययिष्यन् अचाययिष्यः अचाययिष्यतम् अचाययिष्यत अचाययिष्यम् अचाययिष्याव अचाययिष्याम। आत्मनेपदपक्षे अचाययिष्यत अचाययिष्येताम् अचाययिष्यन्त अचाययिष्यथाः अचाययिष्येथाम् अचाययिष्यध्वम् अचाययिष्ये अचाययिष्यावहि अचाययिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। इदानीम् अग्रे चिस्फुरोर्णौ इत्यत्र स्फुर् इति धातुः यः पठितः तद्विषये अपि कथ्यमानानि सन्ति रूपाणि। मूले उच्यते स्फारयति स्फोरयति। व्याख्याता कथयति स्फारयति स्फोरयति इति कथयति। चिस्फुरोर्णौ इति आत्वविकल्पः, नाम आत्वपक्षे स्फारयति तदभावपक्षे स्फोरयति इति भवति इति भावः। तत्र स्फुर् एवमेव स्फुर् इत्येतस्मात् णिचि सति एवं तत्र लघुपदगुणेन ओकारः लभ्यते, तस्य चिस्फुरोर्णौ इत्यनेन विकल्पेन आकारः भवति, स्फारि इति लभ्यते। अस्तु, स्फारि इति ण्यन्तः धातुः लभ्यते इति भावः। आम्, अस्य रूपाणि वदिष्यामः। तत्र मूले अपुस्फरत् अपुस्फुरत् इति रूपद्वयं, नाम आत्वपक्षे अपुस्फरत् इति रूपं दत्तमस्ति, आत्वाभावपक्षे अपुस्फुरत् इति रूपं दत्तं वर्तते। तत्र व्याख्याता किं कथयन्नस्ति, स्फुर इ अत इति स्थिते द्वित्वे कर्तव्ये णवचः आदेशस्य निषिद्धतया, नाम णिच्च च आदेशो न स्यात् द्वित्वे कर्तव्ये इति पूर्वं पठितं खलु। तत्र पुयञ्जपरे इत्यत्र पुयञ्जग्रहणसामर्थ्यात् इति तत्र उक्तं खलु। निषिद्धतया स्फुरित्युकारवतः द्वित्वे ततश्चिस्फुरोर्णौ इति उत्तरखण्डे आत्वविकल्पः, आत्वपक्षे उपधारस्वः इति भावः, एवं खलु। अस्तु, इति विशेषः लुङि अपि अस्माभिः दृष्टः। इदानीम् उभयपक्षे अपि रूपाणि कथयामः।
तत्र आत्वपक्षे आदौ कथयामः। तत्र लटि परस्मैपदपक्षे स्फारयति स्फारयतः स्फारयन्ति, स्फारयसि स्फारयथः स्फारयथ, स्फारयामि स्फारयावः स्फारयामः। आत्मनेपदपक्षे स्फारयते स्फारयेते स्फारयन्ते, स्फारयसे स्फारयेथे स्फारयध्वे, स्फारये स्फारयावहे स्फारयामहे। आम्, तत्र लिटि परस्मैपदपक्षे स्फारयाञ्चकार स्फारयाञ्चक्रतुः स्फारयाञ्चक्रुः, स्फारयाञ्चकर्थ स्फारयाञ्चक्रतुः स्फारयाञ्चक्र स्फारयाञ्चकार स्फारयाञ्चक्र स्फारयाञ्चकृव स्फारयाञ्चकृम। भूलिटि स्फारयां बभूव स्फारयां बभूवतुः स्फारयां बभूवुः स्फारयां बभूविथ स्फारयां बभूवथुः स्फारयां बभूव, स्फारयां बभूव स्फारयां बभूविव स्फारयां बभूविम। असिलिटि स्फारयामास स्फारयामासतुः स्फारयामासुः स्फारयामासिथ स्फारयामासथुः स्फारयामास स्फारयामास स्फारयामासिव स्फारयामासिम। आत्मनेपदपक्षे स्फारयाञ्चक्रे स्फारयाञ्चक्राते स्फारयाञ्चक्रिरे स्फारयाञ्चकृषे स्फारयाञ्चक्राथे स्फारयाञ्चकृड्ढे, स्फारयाञ्चक्रे स्फारयाञ्चकृवहे स्फारयाञ्चक्रिमहे। ततः लुटि परस्मैपदपक्षे स्फारयिता स्फारयितारौ स्फारयितारः स्फारयितासि स्फारयितास्थः स्फारयितास्था, स्फारयितास्मि स्फारयितास्वः स्फारयितास्मः। आत्मनेपदपक्षे स्फारयिता स्फारयितारौ स्फारयितारः स्फारयितासे स्फारयितासाथे स्फारयिताद्वे, स्फारयिताहे स्फारयितास्वहे स्फारयितास्मै। ततः लृटि परस्मैपदपक्षे स्फारयिष्यति स्फारयिष्यतः स्फारयिष्यन्ति स्फारयिष्यति स्फारयिष्यथः स्फारयिष्यथ, स्फारयिष्यामि स्फारयिष्यावः स्फारयिष्यामः। आत्मनेपदपक्षे स्फारयिष्यते स्फारयिष्येते स्फारयिष्यन्ते स्फारयिष्यसे स्फारयिष्येथे स्फारयिष्यद्वे, स्फारयिष्ये स्फारयिष्यावहे स्फारयिष्यामहे। लोटि परस्मैपदपक्षे स्फारयतु स्फारयतात् स्फारयतां स्फारयन्तु स्फारय स्फारयतात् स्फारयतं स्फारयत, स्फारयाणि स्फारयाव स्फारयाम। आत्मनेपदपक्षे स्फारयतां स्फारयेतां स्फारयन्तां स्फारयस्व स्फारयेथां स्फारयध्वं स्फारयै स्फारयावहै स्फारयामहै। ततः लङि परस्मैपदपक्षे अस्फारयत् अस्फारयताम् अस्फारयन्, अस्फारयः अस्फारयतम् अस्फारयत, अस्फारयम् अस्फारयाव अस्फारयाम। आत्मनेपदपक्षे अस्फारयत्ता अस्फारयेताम् अस्फारयन्त अस्फारयथाः अस्फारयेथाम् अस्फारयध्वम्, अस्फारये अस्फारयावहि अस्फारयामहि। विधिनि परस्मैपदपक्षे स्फारयेत् स्फारयेतां स्फारयेयुः स्फारयेः स्फारयेतं स्फारयेत स्फारयेयं स्फारयेव स्फारयेम। आत्मनेपदपक्षे स्फारयेत स्फारयेयातां स्फारयेरन् स्फारयेथाः स्फारयेयाथां स्फारयेध्वं, स्फारयेय स्फारयेवहि स्फारयेमहि। ततः आशीर्लिङ्गे परस्मैपदपक्षे स्फार्यात् स्फार्यास्तां स्फार्यासुः स्फार्याः स्फार्यास्तं स्फार्यास्त स्फार्यासं स्फार्यास्व स्फार्यास्म। आत्मनेपदपक्षे स्फारयिषीष्ठ स्फारयिषीयास्तां स्फारयिषीरन् स्फारयिषीष्ठाः स्फारयिषीयास्थां स्फारयिषीढ्वं, स्फारयिषीय स्फारयिषीवहि स्फारयिषीमहि। लुङि परस्मैपदपक्षे अपुस्फरत् अपुस्फरताम् अपुस्फरन् अपुस्फरः अपुस्फरतम् अपुस्फरत अपुस्फरम् अपुस्फराव अपुस्फराम। आत्मनेपदपक्षे अपुस्फरत अपुस्फरेताम् अपुस्फरन्त अपुस्फरथाः अपुस्फरेथाम् अपुस्फरध्वम् अपुस्फरे अपुस्फरावहि अपुस्फरामहि। अपुस्फुरत् इति तु तत्र आत्वाभावपक्षे मूले उक्तं वर्तते। अस्तु, लृङि परस्मैपदपक्षे अस्फारयिष्यत् अस्फारयिष्यताम् अस्फारयिष्यन् अस्फारयिष्यः अस्फारयिष्यतम् अस्फारयिष्यत, अस्फारयिष्यम् अस्फारयिष्याव अस्फारयिष्याम। आत्मनेपदपक्षे अस्फारयिष्यत अस्फारयिष्येताम् अस्फारयिष्यन्त अस्फारयिष्यथाः अस्फारयिष्येथाम् अस्फारयिष्यध्वम्, अस्फारयिष्ये अस्फारयिष्यावहि अस्फारयिष्यामहि। ततः आत्वाभावपक्षे स्फोरि इत्येव भवति धातुः। अतः लटि परस्मैपदपक्षे स्फोरयति स्फोरयतः स्फोरयन्ति स्फोरयसि स्फोरयथः स्फोरयथ स्फोरयामि स्फोरयावः स्फोरयामः। आत्मनेपदपक्षे स्फोरयते स्फोरयेते स्फोरयन्ते स्फोरयसे स्फोरयेथे स्फोरयध्वे स्फोरये स्फोरयावहे स्फोरयामहे। लिटि परस्मैपदपक्षे स्फोरयाञ्चकार स्फोरयाञ्चक्रतुः स्फोरयाञ्चक्रुः स्फोरयाञ्चकृथ स्फोरयाञ्चकृतुः स्फोरयाञ्चक्र स्फोरयाञ्चकार स्फोरयाञ्चक्र स्फोरयाञ्चकृव स्फोरयाञ्चकृम।
ततः भूलिटि स्फोरयां बभूव स्फोरयां बभूवतुः स्फोरयां बभूवुः स्फोरयां बभूविथ स्फोरयां बभूवथुः स्फोरयां बभूव स्फोरयां बभूव स्फोरयां बभूविव स्फोरयां बभूविम असिलिटि स्फोरयामास स्फोरयामासतुः स्फोरयामासुः स्फोरयामासिथ स्फोरयामासथुः स्फोरयामास स्फोरयामास स्फोरयामासिव स्फोरयामासिम ततः आत्मनेपदपक्षे स्फोरयाञ्चक्रे स्फोरयाञ्चक्राते स्फोरयाञ्चक्रिरे स्फोरयाञ्चकृषे स्फोरयाञ्चक्राथे स्फोरयाञ्चकृड्वे स्फोरयाञ्चक्रे स्फोरयाञ्चकृवहे स्फोरयाञ्चकृमहे ततः लुटि परस्मैपदपक्षे स्फोरयिता स्फोरयितारौ स्फोरयितारः स्फोरयितासि स्फोरयितास्थः स्फोरयितास्था स्फोरयितास्मि स्फोरयितास्वः स्फोरयितास्मः आत्मनेपदपक्षे स्फोरयिता स्फोरयितारौ स्फोरयितारः स्फोरयितासे स्फोरयितासाथे स्फोरयिताद्वहे स्फोरयिताहे स्फोरयितास्वहे स्फोरयितास्महे लृटि परस्मैपदपक्षे स्फोरयिष्यति स्फोरयिष्यतः स्फोरयिष्यन्ति स्फोरयिष्यसि स्फोरयिष्यथः स्फोरयिष्यथः स्फोरयिष्यामि स्फोरयिष्यावः स्फोरयिष्यामः आत्मनेपदपक्षे स्फोरयिष्यते स्फोरयिष्येते स्फोरयिष्यन्ते स्फोरयिष्यसे स्फोरयिष्येथे स्फोरयिष्यद्वहे स्फोरयिष्ये स्फोरयिष्यावहे स्फोरयिष्यामः तथा लोटि परस्मैपदपक्षे स्फोरयतु स्फोरयतात् स्फोरयतां स्फोरयन्तु स्फोरय स्फोरयतात् स्फोरयतं स्फोरयता स्फोरयाणि स्फोरयाव स्फोरयाम आत्मनेपदपक्षे स्फोरयतां स्फोरयेतां स्फोरयन्तां स्फोरयस्व स्फोरयेथां स्फोरयध्वं स्फोरयै स्फोरयावहै स्फोरयामहि तथा लङि परस्मैपदपक्षे अस्फोरयत् अस्फोरयताम् अस्फोरयन् अस्फोरयः अस्फोरयतम् अस्फोरयत अस्फोरयम् अस्फोरयाव अस्फोरयाम आत्मनेपदपक्षे अस्फोरयता अस्फोरयेताम् अस्फोरयन्त अस्फोरयथाः अस्फोरयेथाम् अस्फोरयध्वम् अस्फोरये अस्फोरयावहि अस्फोरयामहि ततः विधिनी परस्मैपदपक्षे स्फोरयेत् स्फोरयेतां स्फोरयेयुः स्फोरयेः स्फोरयेतं स्फोरयेत स्फोरयेयं स्फोरयेव स्फोरयेम आत्मनेपदपक्षे स्फोरयेत स्फोरयेयातां स्फोरयेरन् स्फोरयेथाः स्फोरयेयाथां स्फोरयेध्वं स्फोरयेय स्फोरयेवहि स्फोरयेमहि तथा आशीलिङ्गि परस्मैपदपक्षे स्फोर्यात् स्फोर्यास्तां स्फोर्यासुः स्फोर्याः स्फोर्यास्तं स्फोर्यास्ता स्फोर्यासं स्फोर्यास्व स्फोर्यास्म आत्मनेपदपक्षे स्फोरयिषीष्ट स्फोरयिषीयास्तां स्फोरयिषीरन् स्फोरयिषीष्ठाः स्फोरयिषीयास्थां स्फोरयिषीढ्वं स्फोरयिषीय स्फोरयिषीवहि स्फोरयिषीमहि ततः लुङि परस्मैपदपक्षे अपुस्फुरत् अपुस्फुरताम् अपुस्फुरन् अपुस्फुरः अपुस्फुरतम् अपुस्फुरत अपुस्फुरम् अपुस्फुराव अपुस्फुराम आत्मनेपदपक्षे अपुस्फुरत अपुस्फुरेताम् अपुस्फुरन्त अपुस्फुरतः अपुस्फुरेथाम् अपुस्फुरथाः अपुस्फुरेथाम् अपुस्फुरध्वम् अपुस्फुरे अपुस्फुरावहि अपुस्फुरामहि इति इमानि अत्र रूपाणि भवन्ति लुङि लृङि तु परस्मैपदपक्षे अस्फोरयिष्यत् अस्फोरयिष्यताम् अस्फोरयिष्यन् अस्फोरयिष्यः अस्फोरयिष्यतम् अस्फोरयिष्यत अस्फोरयिष्यम् अस्फोरयिष्याव अस्फोरयिष्याम आत्मनेपदपक्षे अस्फोरयिष्यत अस्फोरयिष्येताम् अस्फोरयिष्यन्त अस्फोरयिष्यथाः अस्फोरयिष्येथाम् अस्फोरयिष्यध्वम् अस्फोरयिष्ये अस्फोरयिष्यावहि अस्फोरयिष्यामहि इति अत्र इमानि रूपाणि भवन्ति इदानीम् अग्रे कश्चन विशेषः अत्र उच्यमानः वर्तते तत्र अन प्राणने इति धातोः व्याजेन तत्र कश्चन विशेषः अस्ति उच्यमानः णत्वविशेषः उच्यमानः वर्तते तत्र तं विशेषम् अपि वयं पठिष्यामः ततः पूर्वमत्र योऽयं धातुः स्वीक्रियमाणः वर्तते तस्य लटः आरभ्य आशीलिङ्गं यावत् रूपाणि वक्ष्यामः व्याख्यात्रा तु लुङि विशेषः उच्यमानः वर्तते णत्वम् आदाय अनप्राणने अदादिगणे पठितः अनिति इति तत्र रूपं साधितं तत्र प्र इति उपसर्गं यदि योजयामः तर्हि प्रान् इति धातुः भवति अणत्वं भवति प्राण इति णिचि प्राणि इति धातुः तत्र
सिद्धः भवति। अतः नाम तत्र णिचि परतः उपधा वृद्धौ सति प्राणी इति धातुः भविष्यति खलु। अतः तस्य लटि परस्मैपदपक्षे प्राणयति, प्र इति उपसर्गः नास्ति चेत् तर्हि तु आनयति इत्येव भविष्यति। सम्यक्। अतः प्र उपसर्गत्वे सति णत्वे च सति लटि परस्मैपदपक्षे प्राणयति, प्राणयतः, प्राणयन्ति, प्राणयसि, प्राणयथः, प्राणयथ, प्राणयामि, प्राणयावः, प्राणयामः। आत्मनेपदपक्षे प्राणयते, प्राणयेते, प्राणयन्ते, प्राणयसे, प्राणयथे, प्राणयध्वे, प्राणये, प्राणयावहे, प्राणयामहे। ततः लिटि परस्मैपदपक्षे प्राणयाञ्चकार, प्राणयाञ्चक्रतुः, प्राणयाञ्चक्रुः, प्राणयाञ्चकर्थ, प्राणयाञ्चक्रतुः, प्राणयाञ्चक्र, प्राणयाञ्चकार, प्राणयाञ्चक्र, प्राणयाञ्चक्रिव, प्राणयाञ्चक्रिम। ततः भुवि लिटि प्राणायां बभूव, प्राणायां बभूवतुः, प्राणायां बभूवुः, प्राणायां बभूविथ, प्राणायां बभूवथुः, प्राणायां बभूव, प्राणायां बभूविव, प्राणायां बभूविम। असि लिटि प्राणायामास, प्राणायामासतुः, प्राणायामासुः, प्राणायामासिथ, प्राणायामासथुः, प्राणायामास, प्राणायामास, प्राणायामासिव, प्राणायामासिम। आत्मनेपदपक्षे प्राणायाञ्चक्रे, प्राणायाञ्चक्राते, प्राणायाञ्चक्रिरे, प्राणायाञ्चकृषे, प्राणायाञ्चक्राथे, प्राणायाञ्चक्रिड्ढे, प्राणायाञ्चक्रे, प्राणायाञ्चक्रिवहे, प्राणायाञ्चक्रिमहे। लुटि परस्मैपदपक्षे प्राणयिता, प्राणयितारौ, प्राणयितारः, प्राणयितासि, प्राणयितास्थः, प्राणयितास्था, प्राणयितास्मि, प्राणयितास्वः, प्राणयितास्मः। आत्मनेपदपक्षे प्राणयिता, प्राणयितारौ, प्राणयितारः, प्राणयितासे, प्राणयितासाथे, प्राणयिताध्वे, प्राणयिताहे, प्राणयितास्वहे, प्राणयितास्महे। लृटि परस्मैपदपक्षे प्राणयिष्यति, प्राणयिष्यतः, प्राणयिष्यन्ति, प्राणयिष्यसि, प्राणयिष्यथः, प्राणयिष्यथः, प्राणयिष्यामि, प्राणयिष्यावः, प्राणयिष्यामः। आत्मनेपदपक्षे प्राणयिष्यते, प्राणयिष्येते, प्राणयिष्यन्ते, प्राणयिष्यसे, प्राणयिष्येथे, प्राणयिष्यध्वे, प्राणयिष्ये, प्राणयिष्यावहे, प्राणयिष्यामहे। लोटि परस्मैपदपक्षे प्राणयतु, प्राणयतात्, प्राणयतां, प्राणयन्तु, प्राणय, प्राणयतात्, प्राणयतं, प्राणयत, प्राणयानि, प्राणयाव, प्राणयाम। आत्मनेपदपक्षे प्राणयतां, प्राणयतां, प्राणयन्तां, प्राणयस्व, प्राणयेथां, प्राणयध्वं, प्राणयै, प्राणयावहै, प्राणयामहै। लङि परस्मैपदपक्षे प्राणयत्, प्राणयतां, प्राणयन्, प्राणयः, प्राणयतं, प्राणयत, प्राणयं, प्राणयाव, प्राणयाम। आत्मनेपदपक्षे प्राणयता, प्राणयेतां, प्राणयन्त, प्राणयत्थाः, प्राणयेथां, प्राणयध्वं, प्राणये, प्राणयावहि, प्राणयामहि। विधिलिङ्गि परस्मैपदपक्षे प्राणयेत्, प्राणयेतां, प्राणयेयुः, प्राणयेः, प्राणयेतं, प्राणयेत, प्राणयेयं, प्राणयेव, प्राणयम। आत्मनेपदपक्षे प्राणयेत, प्राणयेयातां, प्राणयेरन्, प्राणयेथाः, प्राणयेयाथां, प्राणयेध्वं, प्राणयेय, प्राणयेवहि, प्राणयेमहि। ततः आशीलिङ्गि परस्मैपदपक्षे प्राण्यात्, प्राण्यास्तां, प्राण्यासुः, प्राण्याः, प्राण्यास्तं, प्राण्यास्त, प्राण्यासं, प्राण्यास्व, प्राण्यास्म। आत्मनेपदपक्षे प्राणयिषीष्ट, प्राणयिषीयास्तां, प्राणयिषीरन्, प्राणयिषीष्ठाः, प्राणयिषीयास्थां, प्राणयिषीड्ध्वं, प्राणयिषीय, प्राणयिषीवहि, प्राणयिषीमहि इति अत्र भवति विशेषः। इदानीं लुङि तत्र नि इत्यस्य द्वित्वं भवति। तत्र उभयोः अपि नाम अभ्यासे विद्यमानस्य नकारस्य, अभ्यासोत्तरखण्डे विद्यमानस्य च नकारस्यापि णत्वं भवतु, णकारद्वयम् उभयोः अपि णत्वं भवतु इत्येतदर्थं सूत्रं तत्र पठ्यमानमस्ति अग्रे। तद् इदानीं पठनीयमस्ति। किम्? उभौ साभ्यासस्य इति। तत्र उभौ इति प्रथमाविभक्तेः द्विवचनान्तं भवति पदं। साभ्यासस्य इति षष्ठ्यन्तं भवति, षष्ठीविभक्तेः एकवचनान्तं भवति। अभ्यासेन सह साभ्यासं तस्य, साभ्यासस्य इति विग्रहः भवेत्। अस्तु, व्याख्याता कथयति अनितेः इत्यनुवर्तते एवं खलु। तत् सूत्रम् अस्ति, सूत्रं समग्रमेव अनुवर्तते। अनप्राणने इति धातोः इत्यर्थः। रसाभ्यां नोणः इति अधिकृतम् उपसर्गादसमासेऽपि णोपदेशस्य इत्यतः उपसर्गादित्यनुवर्तते। तदाह साभ्यासस्येति न निमित्ते सति इति मूले सूत्रार्थः द्रष्टव्यः। साभ्यासस्य अनितेः उभौ नकारौ णत्वं प्राप्नुतः निमित्ते सति, नाम निमित्तं यदि भवति तर्हि। निमित्तमत्र प्र इत्यत्र विद्यमानः रेफः भवति। एवं किल इति कश्चन विशेषः। अतः
तदेव व्याख्याता कथयति उपसर्गे रेफे सति इत्यर्थः। तद् मयापि उक्तमेव। अग्रे कथयति प्राणिणदिति कथयति प्र अन् इ अत इति स्थिते अनितेः इति णत्वस्य असिद्धत्वात् नि इत्यस्य द्वित्वे उत्तरखण्डे नकारस्य अभ्यासनकारेण व्यवधानात् णत्वे अप्राप्ते उभयोर्नकारयोः अनेन णत्वमित्यर्थः। एवं खलु। अग्रे कञ्चन विचारं कथयति न च पूर्वत्रासिद्धीयमदुर्वचने नाम पूर्वत्रासिद्धीयं दुर्वचने न प्रवर्तते इति निषेधः द्वित्वे कर्तव्ये णत्वस्य असिद्धत्वविरहेण परत्वात् कृते णत्वे ततः पश्चात् द्वित्वे प्राणिणतिति सिद्धम् इति वाच्यम्। तर्हि सूत्रस्य का वा अपेक्षा यदि तेनैव सिद्धं कथयति अतएव पूर्वत्रासिद्धीयमदुर्वचने इत्यस्य अनित्यत्वविज्ञानात् तस्य अनित्यत्वमस्ति। तर्हि तस्य अनित्यत्वेन किं कर्तव्यं तेन ऊर्णुना वा इत्यत्र णत्वात् पूर्वमेव नुशब्दस्य द्वित्वे कृते अभ्यासोत्तरखण्डे णत्वाभावसिद्धिरित्यन्यत्र विस्तरः इति प्रयोजनमस्ति। यद्यपि मूले एते विचाराः नोक्ताः तथापि अत्र श्रुत्वा अस्माभिः अवधारयिष्यन्ते यदि नूनमेव अग्रे क्वचित् प्रकरणेषु प्रयोजनाय इदं भविष्यति इति। सम्यक् अस्तु। तर्हि लुङि परस्मैपदपक्षे प्राणिणत् प्राणिणतां प्राणिणन् प्राणिणः प्राणिणतं प्राणिणत प्राणिणं प्राणिणाव प्राणिणाम आत्मनेपदपक्षे प्राणिणता प्राणिणेतां प्राणिणन्त प्राणिणथाः प्राणिणेथां प्राणिणध्वं प्राणिणे प्राणिणावहि प्राणिणामहि। लृङि परस्मैपदपक्षे प्राणयिष्यत् प्राणयिष्यतां प्राणयिष्यन् प्राणयिष्यः प्राणयिष्यतं प्राणयिष्यत प्राणयिष्यं प्राणयिष्याव प्राणयिष्याम आत्मनेपदपक्षे प्राणयिष्यत प्राणयिष्येतां प्राणयिष्यन्त प्राणयिष्यथाः प्राणयिष्येथां प्राणयिष्यध्वं प्राणयिष्ये प्राणयिष्यावहे प्राणयिष्यावहि प्राणयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। समीचीनम्। इदानीम् अग्रे कः विशेषः अस्ति तत् पश्यामः। तत्र इणः स्थाने गमि इति आदेशविधायकं सूत्रं पठ्यमानम् अस्ति द्वितीयाध्यायस्थं सूत्रम्। णिचि परतः इणधातोः स्थाने गमि इति आदेशः भवति तदर्थं सूत्रं पठ्यते। अर्थात् तत्र इणगतौ इति धातोः णिचि विशिष्टां व्यवस्थां वयं पठन्तः स्मः इति भावः। सूत्रं भवति चूरादिगणे च अन्तिमम् इदं सूत्रं भवति। अन्ये तु सिद्धान्ताः वार्तिकानि वा अग्रे अस्माभिः पठिष्यन्ते एव। अस्तु। तत्र सूत्रं णौ गमिरबोधने इत्यस्ति। णौ इति सप्तम्यन्तं भवति। सप्तमी विभक्तेः एकवचनान्तं भवति। गमिरबोधने इत्यस्ति अग्रे। गमिः इति प्रथमान्तम् अबोधने इति सप्तम्यन्तं भवति। न बोधनम् अबोधनं तस्मिन् अबोधने इति तत्पुरुष नय तत्पुरुषसमासो भवति। व्याख्याता कथयति इणो गालुङि इत्यतः इणः इत्यनुवर्तते तदाह इणो गमिरिति। मूले सूत्रार्थः द्रष्टव्यः। कथयति तत्र इणः गमिः स्यात् णौ नाम इणगतौ इति योऽयं धातुः वर्तते तस्य तत्र मकारात् इकारः उच्चारणार्थः इति कथयति। नाम गमि इति आदेशः भवति। गमि इति आदेशे यः मकारात् परतः इकारः दृश्यते सः तु केवलः उच्चारणार्थः एव वर्तते। तस्य अन्यद्भिन्नं प्रयोजनं नास्ति इति। अग्रे कथयति गमयति इति। अत्र गमि इति आदेशः जातः णिच् अणिच् परतः तु अस्ति एव। कथयति प्रापयति इत्यर्थः। एवं खलु। नाम तदेव अत्र णिचि परतः वृद्धिः भवति परन्तु अमन्तत्वात् प्रकृते ह्रस्वः भवति। जनी जुरुष्णसुरञ्जो मन्ताश्च इति पठितं खलु। अमन्तत्वम् अस्ति अस्य। अतः
लटिपरस्मैपदपक्षे गमयति गमयतः गमयन्ति गमयसि गमयथः गमयथ गमयामि गमयावः गमयामः आत्मनेपदपक्षे गमयते गमयेते गमयन्ते गमयसे गमयेथे गमयध्वे गमये गमयावहे गमयामहे। ततः लिटिपरस्मैपदपक्षे गमयान् चकार गमयान् चक्रतुः गमयान् चक्रुः गमयान् चकर्थ गमयान् चक्रतुः गमयान् चक्र गमयान् चकार गमयान् चक्र गमयान् चकृभ गमयान् चकृम। भूलिटि गमयां बभूव गमयां बभूवतुः गमयां बभूवुः गमयां बभूविथ गमयां बभूवथुः गमयां बभूव गमयां बभूव गमयां बभूविव गमयां बभूविम। असिलिटि गमयामास गमयामासतुः गमयामासुः गमयामासिथ गमयामासथुः गमयामास गमयामास गमयामासिव गमयामासिम। आत्मनेपदपक्षे गमयान् चक्रे गमयान् चक्राते गमयान् चक्रिरे गमयान् चक्रिषे गमयान् चक्राथे गमयान् चक्रिड्वे गमयान् चक्रे गमयान् चक्रिवहे गमयान् चक्रिमहे। ततः लुटिपरस्मैपदपक्षे गमयिता गमयितारौ गमयितारः गमयितासि गमयितास्थः गमयितास्थ गमयितास्मि गमयितास्वः गमयितास्मः। आत्मनेपदपक्षे गमयिता गमयितारौ गमयितारः गमयितासे गमयितासाथे गमयिताध्वे गमयिताहे गमयितास्वहे गमयितास्महे। लृटिपरस्मैपदपक्षे गमयिष्यति गमयिष्यतः गमयिष्यन्ति गमयिष्यसि गमयिष्यथः गमयिष्यथः गमयिष्यामि गमयिष्यावः गमयिष्यामः। आत्मनेपदपक्षे गमयिष्यते गमयिष्येते गमयिष्यन्ते गमयिष्यसे गमयिष्येथे गमयिष्यध्वे गमयिष्ये गमयिष्यावहे गमयिष्यामहे। लोटिपरस्मैपदपक्षे गमयतु गमयतात् गमयतां गमयन्तु गमय गमयतात् गमयतं गमयत गमयानि गमयाव गमयाम। आत्मनेपदपक्षे गमयतां गमयेतां गमयन्तां गमयस्व गमयेथां गमयध्वं गमयै गमयावहै गमयामहै। लङिपरस्मैपदपक्षे अगमयत् अगमयताम् अगमयन् अगमयः अगमयतम् अगमयत अगमयम् अगमयाव अगमयाम। आत्मनेपदपक्षे अगमयत अगमयेताम् अगमयन्त अगमयथाः अगमयेथाम् अगमयध्वम् अगमये अगमयावहि अगमयामहि। विलिङ्गिपरस्मैपदपक्षे गमयेत् गमयेतां गमयेयुः गमयेः गमयेतं गमयेत गमयेयं गमयेव गमयेम। आत्मनेपदपक्षे गमयेत गमयेयाथां गमयेरन् गमयेथाः गमयेयाथां गमयेध्वं गमयेय गमयेवहि गमयेमहि। ततः विधिलिङ्गि नैव आश्लिङ्गिपरस्मैपदपक्षे गम्यात् गम्यास्तां गम्यासुः गम्याः गम्यास्तं गम्यास्त गम्यासं गम्यास्व गम्यास्म। आत्मनेपदपक्षे गमयीषीष्ठ गमयीषीयास्तां गमयीषीरन् गमयीषीष्ठाः गमयीषीयास्थां गमयीषीढ्वं गमयीषीय गमयीषीवहि गमयीषीमहि। ततः लुङिपरस्मैपदपक्षे अजीगमत् अजीगमताम् अजीगमन् अजीगमः अजीगमतम् अजीगमत अजीगमम् अजीगमाव अजीगमाम। आत्मनेपदपक्षे अजीगमत अजीगमेताम् अजीगमन्त अजीगमथाः अजीगमेथाम् अजीगमध्वम् अजीगमे अजीगमावहि अजीगमामहि। लृङिपरस्मैपदपक्षे अगमयिष्यत् अगमयिष्यताम् अगमयिष्यन् अगमयिष्यः अगमयिष्यतम् अगमयिष्यत अगमयिष्यम् अगमयिष्याव अगमयिष्याम। आत्मनेपदपक्षे अगमयिष्यत अगमयिष्येताम् अगमयिष्यन्त अगमयिष्यथाः अगमयिष्येथाम् अगमयिष्यध्वम् अगमयिष्ये अगमयिष्यावहि अगमयिष्यामहि। इति इमानि अत्र रूपाणि भवन्ति। अग्रे कथयति बोधने तु प्रत्यायति इति कथयति बोधयति इत्यर्थः। तत्र इण ततश्च णिच् वृद्धिः ऐ नैव तत्र प्रति इति उपसर्गोऽपि अस्ति खलु। तर्हि प्रति इ नाम प्रति उपसर्गपूर्वकात् इण धातोः णिचि सति प्रति इ इति भवति। ततः अचन्यणित् इत्यनेन वृद्धिः भवति प्रति ऐ इ आयादेशः प्रति आय इ। तत्र पुनः यण् भवति प्रत्यायि एवं खलु। प्रति आयि प्रत्यायि इति धातुः सिद्धः भवति। अस्य लटिपरस्मैपदपक्षे रूपम् उक्तमस्ति मूले प्रत्याययति बोधयति इत्यर्थः इति व्याख्याता कथयति। अस्तु रूपाणि वदामः। लटिपरस्मैपदपक्षे प्रत्याययति प्रत्याययतः प्रत्याययन्ति प्रत्याययसि प्रत्याययथः प्रत्याययथ प्रत्याययामि प्रत्याययावः प्रत्याययामः। आत्मनेपदपक्षे प्रत्याययते प्रत्याययेते प्रत्याययन्ते प्रत्याययसे प्रत्याययेथे प्रत्याययध्वे प्रत्यायये प्रत्याययावहि
प्रत्यया कथं प्रत्यायये प्रत्याययावहे प्रत्याययामहे एवं खलु लिटि परस्मैपदपक्षे प्रत्याययाञ्चकार प्रत्याययाञ्चक्रतुः प्रत्याययाञ्चक्रुः प्रत्याययाञ्चकर्थ प्रत्याययाञ्चक्रतुः प्रत्याययाञ्चक्र प्रत्याययाञ्चकार प्रत्याययाञ्चकर प्रत्याययाञ्चक्रुव प्रत्याययाञ्चकृम भूलिटि प्रत्याययां बभूव प्रत्याययां बभूवतुः प्रत्याययां बभूवुः प्रत्याययां बभूविथ प्रत्याययां बभूवथुः प्रत्याययां बभूव प्रत्याययां बभूव प्रत्याययां बभूविव प्रत्याययां बभूविम असिलिटि प्रत्याययामास प्रत्याययामासतुः प्रत्याययामासुः प्रत्याययामासिथ प्रत्याययामासतुः प्रत्याययामास प्रत्याययामास प्रत्याययामासिव प्रत्याययामासिम ततः लुटि परस्मैपदपक्षे अनैव लिटि आत्मनेपदपक्षे प्रत्याययाञ्चक्रे प्रत्याययाञ्चक्राते प्रत्याययाञ्चक्रिरे प्रत्याययाञ्चकृषे प्रत्याययाञ्चक्राथे प्रत्याययाञ्चकृड्भे प्रत्याययाञ्चक्रे प्रत्याययाञ्चकृवहे प्रत्याययाञ्चकृमहे ततः लुटि परस्मैपदपक्षे प्रत्याययितासि प्रत्याययिता प्रत्याययितारौ प्रत्याययितारः प्रत्याययितासि प्रत्याययितास्थः प्रत्याययितास्थ प्रत्याययितासि प्रत्याययितास्मि प्रत्याययितास्वः प्रत्याययितास्मः आत्मनेपदपक्षे प्रत्याययितासे नैव प्रत्याययिता प्रत्याययितारौ प्रत्याययितारः प्रत्याययितासे प्रत्याययितासाथे प्रत्याययिताद्वे प्रत्याययिताहे प्रत्याययितास्वहे प्रत्याययितास्महे ततः लृटि परस्मैपदपक्षे प्रत्याययिष्यति प्रत्याययिष्यतः प्रत्याययिष्यन्ति प्रत्याययिष्यसि प्रत्याययिष्यथः प्रत्याययिष्यथः प्रत्याययिष्यामि प्रत्याययिष्यावः प्रत्याययिष्यामः आत्मनेपदपक्षे प्रत्याययिष्यते प्रत्याययिष्येते प्रत्याययिष्यन्ते प्रत्याययिष्यसे प्रत्याययिष्येथे प्रत्याययिष्यद्वे प्रत्याययिष्ये प्रत्याययिष्यावहे प्रत्याययिष्यामहे लोटि परस्मैपदपक्षे प्रत्याययतु प्रत्याययतात् प्रत्याययतां प्रत्याययन्तु प्रत्याययतात् प्रत्याययतं प्रत्याययत प्रत्याययाणि प्रत्याययानि प्रत्याययाव प्रत्याययाम आत्मनेपदपक्षे प्रत्याययतां प्रत्याययेतां प्रत्याययन्तां प्रत्याययस्व प्रत्याययेथां प्रत्याययध्वं प्रत्यायये प्रत्याययावहि प्रत्याययामहि समीचीनम् इदानीं लङि परस्मैपदपक्षे तत्र प्रत्याययत् प्रत्याययतां प्रत्याययन् प्रत्याययः प्रत्याययतं प्रत्याययत प्रत्याययं प्रत्याययाव प्रत्याययाम आत्मनेपदपक्षे प्रत्याययत प्रत्याययेतां प्रत्याययन्त प्रत्याययथाः प्रत्याययेथां प्रत्याययध्वं प्रत्यायये प्रत्याययावहि प्रत्याययामहि ततः विधिलिङ्गि परस्मैपदपक्षे प्रत्याययेत् प्रत्याययेतां प्रत्याययेयुः प्रत्याययेः प्रत्याययेतं प्रत्याययेत प्रत्याययेयं प्रत्याययेव प्रत्याययेम आत्मनेपदपक्षे प्रत्याययेत प्रत्याययेयातां प्रत्याययेरन् प्रत्याययेथाः प्रत्याययेयाथां प्रत्याययेध्वं प्रत्याययेय प्रत्याययेवहि प्रत्याययेमहि ततः नैव लृङि नैव अग्रे लकारः भवति आशीलिङ्गलकारः अतः परस्मैपदपक्षे प्रत्यायय्यात् प्रत्यायय्यस्तां प्रत्यायय्यस्सुः नैव प्रत्याय्यात् प्रत्याय्यास्तां प्रत्याय्यासुः प्रत्याय्याः प्रत्याय्यास्तं प्रत्याय्यास्त प्रत्याय्यासं प्रत्याय्यास्व प्रत्याय्यास्म आत्मनेपदपक्षे
प्रत्याययीशीष्ट प्रत्याययीशीयास्तां प्रत्याययीशीरन् प्रत्याययीशीष्ठाः प्रत्याययीशीयास्थां प्रत्याययीशीढ्वं प्रत्याययीशीय प्रत्याययीशीवहि प्रत्याययीशीमहि। लुङि तु तत्र व्याख्यात्रारूपम् उक्तमस्ति प्रत्यायियत् एवं खलु। तत्र व्याख्याता कथयति इणो णिचि इणो यणिति यणं बाधित्वा परत्वात् वृद्धौ आयादेशे आय इ अत इति स्थिते इ इत्यस्य द्वित्वं न च द्वित्वे कार्ये अजादेश णौ अजादेशस्य निषिद्धत्वात् वृद्धेर्निषेधः शङ्क्यः अजादेर्द्वितीयस्य इति णिचो द्वित्वे उत्तरखण्डे अवर्णाभावात् नाम तत्र उत्तरखण्डे अवर्णात्वमपि खलु उपेक्षितं यदि निच्च च आदेशः स्यात् द्वित्वे कर्तव्य इति वक्तव्यं तर्हि एवं खलु। अतः कथयति प्रत्याययति इति क्षन्तव्यः लुङि प्रत्यायियत् इति प्रत्यायियत् इति रूपं लुङि भवति। अतः प्रत्यायियत् प्रत्यायीयतां प्रत्यायीयन् प्रत्यायियत् प्रत्यायीयः प्रत्यायीयतं प्रत्यायीयता प्रत्यायेयं प्रत्यायेयाव प्रत्यायेयाम आत्मनेपदपक्षे प्रत्यायीयता प्रत्यायीयेतां प्रत्यायीयन्त प्रत्यायीयथाः प्रत्यायेयथां प्रत्यायीयध्वं प्रत्यायिये प्रत्यायियावहि प्रत्यायियामहि। लृङ्लकारे परस्मैपदपक्षे प्रत्याययिष्यत् प्रत्याययिष्यतां प्रत्याययिष्यन् प्रत्याययिष्यः प्रत्याययिष्यतं प्रत्याययिष्यत प्रत्याययिष्यं प्रत्याययिष्याव प्रत्याययिष्याम आत्मनेपदपक्षे प्रत्याययिष्यत प्रत्याययिष्येतां प्रत्याययिष्यन्त प्रत्याययिष्यथाः प्रत्याययिष्येथां प्रत्याययिष्यध्वं प्रत्याययिष्ये प्रत्याययिष्यावहि प्रत्याययिष्यामहि इति अत्रत्यः कश्चन भवति विशेषः। अधुना अग्रे किमुच्यमानम् अस्ति इति पश्यामः। तत्र कथयति व्याख्याता किमिति चेत् अग्रे इक् स्मरणे इति धातोः विषये विशेषः उच्यमानः वर्तते। तत्र इक् धातुः अस्माभिः पूर्वं पठितः वर्तते। स्मरणार्थकः सः धातुः भवति। स्मरणार्थकः अयं धातुः भवति। अदादिगणे च अयं धातुः अस्माभिः पठितः वर्तते। व्याख्याता कथयति इक् स्मरणे इत्यस्य इण्वत्वम् उक्तं स्मारयति। नाम इण्वद्भावः पूर्वं पठितः खलु। इण्वदिकः इण्वदिक् इति अधिगमयति कथयति स्मारयति इत्यर्थः एवं खलु। अतः अस्य रूपाणि अत्र कथयिष्यामः। तत्र लटि णिचि अधि उपसर्गपूर्वक इक् धातोः तत्र इण्वदिकः इत्यनेन इण्वद्भावे सति णौगमिरबोधन इत्यनेन गम इति आदेशः भवति। अधिगम इ उपधा वृद्धिः अधिगाम इ जनी जृक्सनुरञ्जोमन्ताश्च इत्यनेन मित्वं मित्वात् ह्रस्वः अधिगमि इति धातुः जायते। अस्य लटि परस्मैपदपक्षे अधिगमयति अधिगमयतः अधिगमयन्ति अधिगमयसि अधिगमयथः अधिगमयथ अधिगमयामि अधिगमयावः अधिगमयामः आत्मनेपदपक्षे अधिगमयते अधिगमयेते अधिगमयन्ते अधिगमयसे अधिगमयेथे अधिगमयध्वे अधिगमये अधिगमयावहे अधिगमयामहे लिटि परस्मैपदपक्षे अधिगमयाञ्चकार अधिगमयाञ्चक्रतुः अधिगमयाञ्चक्रुः अधिगमयाञ्चकर्थ अधिगमयाञ्चक्रतुः अधिगमयाञ्चक्र अधिगमयाञ्चकार अधिगमयाञ्चकर अधिगमयाञ्चकृप अधिगमयाञ्चकृम भुविलिटि अधिगमयां बभूव अधिगमयां बभूवतुः अधिगमयां बभूवुः अधिगमयां बभूवथुः अधिगमयां बभूविथ अधिगमयां बभूव अधिगमयां बभूव अधिगमयां बभूविव अधिगमयां बभूमिव असिलिटि अधिगमयामास अधिगमयामासतुः अधिगमयामासुः अधिगमयामास मासिथ अधिगमयामासथुः अधिगमयामास अधिगमयामास अधिगमयामासिव अधिगमयामासिम। ततः आत्मनेपदपक्षे अधिगमयाञ्चक्रे अधिगमयाञ्चक्राते अधिगमयाञ्चक्रिरे अधिगमयाञ्चकृषे अधिगमयाञ्चक्राथे अधिगमयाञ्चकृड्भे अधिगमयाञ्चक्रे अधिगमयाञ्चकृवहे अधिगमयाञ्चक्रिमहे। ततः
लुटिपरस्मैपदपक्षे अधिगमयिता अधिगमयितारौ अधिगमयितारः अधिगमयितासि अधिगमयितास्थः अधिगमयितास्थ अधिगमयितास्मि अधिगमयितास्वः अधिगमयितास्मः आत्मनेपदपक्षे अधिगमयिता अधिगमयितारौ अधिगमयितारः अधिगमयितासे अधिगमयितासाथे अधिगमयिताद्भे अधिगमयिताहे अधिगमयितास्वहे अधिगमयितास्महे लृटिपरस्मैपदपक्षे अधिगमयिष्यति अधिगमयिष्यतः अधिगमयिष्यन्ति अधिगमयिष्यसि अधिगमयिष्यथः अधिगमयिष्यथ अधिगमयिष्यामि अधिगमयिष्यावः अधिगमयिष्यामः यतः अधिपूर्वकतया एव अयं धातुः प्रयुज्यते इति पूर्वं पठितं खलु अतः अधि उपसर्गः स्वीकृतः अस्तु लृटि आत्मनेपदपक्षे अधिगमयिष्यते अधिगमयिष्येते अधिगमयिष्यन्ते अधिगमयिष्यसे अधिगमयिष्येथे अधिगमयिष्यद्वे अधिगमयिष्ये अधिगमयिष्यावहे अधिगमयिष्यामहे लोटिपरस्मैपदपक्षे अधिगमयतु अधिगमयतात् अधिगमयताम् अधिगमयन्तु अधिगमय अधिगमयतात् अधिगमयतम् अधिगमयत अधिगमयानि अधिगमयाव अधिगमयाम आत्मनेपदपक्षे अधिगमयताम् अधिगमयेताम् अधिगमयन्ताम् अधिगमयस्व अधिगमयेथाम् अधिगमयेध्वम् अधिगमये अधिगमयावहि अधिगमयामहि ततः लुङि नैव लङि परस्मैपदपक्षे अध्यगमयत् अध्यगमयताम् अध्यगमयन् अध्यगमयः अध्यगमयतम् अध्यगमयत अध्यगमयम् अध्यगमयाव अध्यगमयाम आत्मनेपदपक्षे अध्यगमयता अध्यगमयेताम् अध्यगमयन्त अध्यगमयथाः अध्यगमयेथाम् अध्यगमयध्वम् अध्यगमये अध्यगमयावहि अध्यगमयामहि विधिलिङि परस्मैपदपक्षे अधिगमयेत् अधिगमयेताम् अधिगमयेयुः अधिगमयेः अधिगमयेतम् अधिगमयेत अधिगमयेयम् अधिगमयेव अधिगमयेम आत्मनेपदपक्षे अधिगमयेत अधिगमयेयाताम् अधिगमयेरन् अधिगमयेथाः अधिगमयेयाथाम् अधिगमयेध्वम् अधिगमयेय अधिगमयेवहि अधिगमयेमहि ततः आशीलिङि परस्मैपदपक्षे अधिगम्यात् अधिगम्यास्ताम् अधिगम्यासुः अधिगम्याः अधिगम्यास्तम् अधिगम्यास्थ अधिगम्यासम् अधिगम्यास्व अधिगम्यास्म आत्मनेपदपक्षे अधिगमयीशीष्ट अधिगमयीषीयास्ताम् अधिगमयीषीढ्वम् अधिगमयीषीष्ठाः अधिगमयीषीयास्थाम् अधिगमयीषीढ्वम् क्षन्तव्य पुनः वदामि अधिगमयीशीष्ट अधिगमयीषीयास्थाम् अधिगमयीषीरन् अधिगमयीषीष्ठाः अधिगमयीषीयास्थाम् अधिगमयीषीढ्वम् अधिगमयीषीय अधिगमयीषीवहि अधिगमयीषीमहि ततः लुङि परस्मैपदपक्षे अध्यजीगमत् अध्यजीगमताम् अध्यजीगमन् अध्यजीगमः अध्यजीगमतम् अध्यजीगमत अध्यजीगमम् अध्यजीगमाव अध्यजीगमाम आत्मनेपदपक्षे अध्यजीगमत अध्यजीगमेताम् अध्यजीगमन्त अध्यजीगमथाः अध्यजीगमेथाम् अध्यजीगमध्वम् अध्यजीगमे अध्यजीगमावहि अध्यजीगमामहि लृङि परस्मैपदपक्षे अध्यगमयिष्यत् अध्यगमयिष्यताम् अध्यगमयिष्यन् अध्यगमयिष्यः अध्यगमयिष्यतम् अध्यगमयिष्यत अध्यगमयिष्यम् अध्यगमयिष्याव अध्यगमयिष्याम आत्मनेपदपक्षे अध्यगमयिष्यत अध्यगमयिष्येताम् अध्यगमयिष्यन्त अध्यगमयिष्यथाः अध्यगमयिष्येथाम् अध्यगमयिष्यध्वम् अध्यगमयिष्ये अध्यगमयिष्यावहि अध्यगमयिष्यामहि ततः अग्रे इदानीं हन् धातोः णिचि कश्चन विशेषः उच्यमानः वर्तते तत्र व्याख्याता कथयति हन्तेर्नितिणिति च तकारादेशम् उक्तं णौ स्मारयति हनस्तोचिण्णलोः इति पूर्वं पठितं खलु तत्र कथयति च अग्रे कुत्वमिति हस्यति शेषः केन हो हन्तेन्नेषु इत्यनेन सूत्रेण उपधावृद्धिमत्वा आहा घातयति लुङि अजीघततु इति अतः रूपाणि साधयामः लटि परस्मैपदपक्षे घातयति घातयतः घातयन्ति घातयसि घातयत्थः घातयथ घातयामि घातयावः घातयामः आत्मनेपदपक्षे घातयते घातयेते घातयन्ते घातयसे घातयेथे घातयध्वे घातये घातयावहे घातयामहे लिटि परस्मैपदपक्षे घातयाञ्चकार घातयाञ्चक्रतुः घातयाञ्चक्रुः घातयाञ्चकर्थ घातयाञ्चक्रतुः घातयाञ्चक्र घातयाञ्चकार घातयाञ्चकर घातयाञ्चकृव घातयाञ्चकृम भुवि लिटि
घातयां बभूव घातयां बभूवतुः घातयां बभूवुः घातयां बभूविथ घातयां बभूवथुः घातयां बभूव घातयां बभूव घातयां बभूविव घातयां बभूविम असिडिटी घातयामास घातयामासतुः घातयामासुः घातयामासिथ घातयामासथुः घातयामास घातयामास घातयामासिव घातयामासिम। ततः आत्मनेपदपक्षे घातयाञ्चक्रे घातयाञ्चक्राते घातयाञ्चक्रिरे घातयाञ्चक्रिषे घातयाञ्चक्राथे घातयाञ्चक्रिढ्वे घातयाञ्चक्रे घातयाञ्चक्रिभे घातयाञ्चक्रिमहे। लुटि परस्मैपदपक्षे घातयिता घातयितारौ घातयितारः घातयितासि घातयितास्थः घातयितास्थ घातयितास्मि घातयितास्वः घातयितास्मः। आत्मनेपदपक्षे घातयिता घातयितारौ घातयितारः घातयितासे घातयितासाथे घातयिताध्वे घातयिता है घातयितास्वहे घातयितास्महे। लृटि परस्मैपदपक्षे घातयिष्यति घातयिष्यतः घातयिष्यन्ति घातयिष्यसि घातयिष्यथः घातयिष्यथ घातयिष्यामि घातयिष्यावः घातयिष्यामः। आत्मनेपदपक्षे घातयिष्यते घातयिष्येते घातयिष्यन्ते घातयिष्यसे घातयिष्येथे घातयिष्यद्वे घातयिष्ये घातयिष्यावहे घातयिष्यामहे। ततः लोटि परस्मैपदपक्षे घातयतु घातयतात घातयतां घातयन्तु घातय घातयतात घातयतं घातयता घातयानि घातयाव घातयाम। आत्मनेपदपक्षे घातयतां घातयेतां घातयन्तां घातयस्व घातयेथां घातयध्वं घातयै घातयावहै घातयामहि। लङि परस्मैपदपक्षे अघातयत् अघातयताम् अघातयन् अघातयः अघातयतम् अघातयता अघातयम् अघातयाव अघातयाम। आत्मनेपदपक्षे अघातयता अघातयेताम् अघातयन्ता अघातयथाः अघातयेथाम् अघातयध्वम् अघातये अघातयावहि अघातयामहि। विधिलिङ्गि परस्मैपदपक्षे घातयेत् घातयेतां घातयेयुः घातयेः घातयेतं घातयेत घातयेयं घातयेव घातयेम। आत्मनेपदपक्षे घातयेत घातयेयातां घातयेरन् घातयेथाः घातयेयाथां घातयेध्वं घातयेय घातयेवहि घातयेमहि। आशीर्लिङ्गि परस्मैपदपक्षे घात्यात् घात्यास्तां घात्यासुः घात्याः घात्यास्तं घात्यास्ता घात्यासं घात्यास्व घात्यास्म। आत्मनेपदपक्षे घातयीशीष्ठ घातयीषीयास्तां घातयीषीरन् घातयीशीष्ठाः घातयीषीयास्थां घातयीषीढ्वं घातयीषीय घातयीषीवहि घातयीषीमहि। ततः लुङि परस्मैपदपक्षे अजीघतत् अजीघतेताम् अजीघतन्त अजीघतताः अजीघतत्थाः नैव नैव परस्मैपदपक्षात् वदामि अजीघतत् अजीघतताम् अजीघतन् अजीघतः अजीघततम् अजीघतता अजीघतम् अजीघताव अजीघताम। आत्मनेपदपक्षे अजीघतता अजीघतेताम् अजीघतन्त अजीघतथाः अजीघतेथाम् अजीघतध्वम् अचीघते अचीघतावहि अचीघतामहि अजीघते अजीघतावहि अजीघतामहि। लृङि परस्मैपदपक्षे तत्र अघातयिष्यत् अघातयिष्यताम् अघातयिष्यन् अघातयिष्यः अघातयिष्यतम् अघातयिष्यत अघातयिष्यम् अघातयिष्याव अघातयिष्याम। आत्मनेपदपक्षे अघातयिष्यत अघातयिष्येताम् अघातयिष्यन्त अघातयिष्यथाः अघातयिष्येथाम् अघातयिष्यध्वम् अघातयिष्ये अघातयिष्यावहि अघातयिष्यामहि इति इमानि रूपाणि अत्र भवन्ति। इदानीम् अग्रे ईर्ष्य धातोः भ्वादिगणे धातुः पठितः आसीत् अस्माभिः। तद्धातोः कश्चन विशेषः उच्यते। तत्र ईर्ष्ययति इति लटि परस्मैपदपक्षे रूपम् उच्यमानम् अस्ति। व्याख्याता कथयति व्याख्याता इतः पूर्वमुक्तं खलु लुङि अजीघतत् तानि रूपाणि अस्माभिः उक्तानि। अस्तु कथयति ईर्ष्यते ऋणौ रूपं नाम ईर्ष्यधातोः णिच् प्रत्ययः विधीयते। तत्र ईर्ष्या ईर्षि इति धातुः सम्पद्यते। ईर्षि इति ण्यन्तस्य धातोः ईर्ष्ययति इत्यादीनि रूपाणि भवन्ति यानि तानि वयम् अग्रिमे पाठे द्रक्ष्यामः। अद्यतनपाठस्तावत्
अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ती च नैर्गुण्यैर्महर्षिभिरहरिदिवन्दोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्या पञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च णिच् प्रकरणस्यास्य अस्माकं क्रमे एषः तत्र षोडशः पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।